Can you end class little bit early because tomorrow we have assembly, my class assembly. I need to practice my lines. Sure. Start now. Okay, Yes. I'll start. Book. अस्मद्गुरुभ्यो नमः। हरिः ओम्। दशं वृषभो विश्वरूपः छन्दोऽभ्योऽद्यमृतात् सम्बभूव समेन्द्रो मेधया स्पृणोतु अमृतस्य देवधारणो भूयासम् शरीरं मे विचर्षणम् जिह्वा मे मधुमत्तमा कर्णाभ्यां भूरिविष्टुवम् ब्रह्मणः कोशोऽसि मेधया पीता श्रुतं मे गोपाय। अथ नारायण उपनिषत्। अथ पुरुषो ह वै नारायणः कामयत प्रजा सजेयेति। पुरुषो वै नारायणो कामयत प्रजा सृजेति। नारायणात् प्राणो जायते। नारायणात् प्राणो जायते। नारायणात् प्राणो जायते। मनः सर्वेन्द्रियाणि च खं वायुर्ज्योतिरापः पृथिवी विश्वस्य धारिणी। ज्योतिरापः पृथिवी विश्वस्य धारिणी। नारायणात् ब्रह्मा जायते। नारायणात् ब्रह्मा जायते। नारायणात् ब्रह्मा जायते। नारायणात् रुद्रो जायते। नारायणात् रुद्रो जायते। नारायणात् रुद्रो जायते। नारायणादिन्द्रो जायते। नारायणादिन्द्रो जायते। नारायणादिन्द्रो जायते। नारायणात् प्रजापतयः प्रजायन्ते। नारायणात् प्रजापतयः प्रजायन्ते। नारायणात् प्रजापतयः प्रजायन्ते। नारायणात् द्वादशादित्या रुद्रा वसवः सर्वाणि च छन्दागुंसि। नारायणात् द्वादशादित्या रुद्रा वसवः सर्वाणि च छन्दागुंसि। नारायणात् द्वादशादित्या रुद्रा वसवः सर्वाणि च छन्दागुंसि। नारायणादेव समुत्पद्यन्ते। नारायणे प्रलीयन्ते। नारायणे प्रवर्तन्ते। ॐ अथ नित्यो नारायणः ब्रह्मा नारायणः शिवश्च नारायणः
शक्रश्च नारायणः द्यावा पृथिव्यौ च नारायणः कालश्च नारायणः दिशश्च नारायणः ऊर्ध्वश्च नारायणः अधश्च नारायणः अन्तर्बहिश्च नारायणः नारायण एवेदगं सर्वम् यद्भूतं यच्च भव्यम् निष्कलो निरञ्जनो निर्विकल्पो निराख्यातः शुद्धो देव एको नारायणः निष्कलो निरञ्जनो निर्विकल्पो निराख्यातः शुद्धो देव एको नारायणः न द्वितीयोऽस्ति कश्चित् य एवं वेद स विष्णुरेव भवति स विष्णुरेव भवति ओमित्यग्रे व्याहरेत् नम इति पश्चात् नारायणायेत्युपरिष्टात् ओमित्येकाक्षरम् नम इति द्वे अक्षरे नारायणायेति पञ्च अक्षराणि एतद्वै नारायणस्याष्टाक्षरं पदम् यो ह वै नारायणस्याष्टाक्षरं पदमध्येति अनपभ्रवः सर्वमायुरेति अनपभ्रवः सर्वमायुरेति सर्वमायुरेति विन्दते प्रजापत्यगं रायस्पोषं गौपत्यम् पोषं गौपत्यम्
गौपत्यं ततोऽमृतत्वमश्नुते ततोऽमृतत्वमश्नुत इति मश्नुत इति मश्नुत इति य एवं वेद प्रत्यगानन्दं ब्रह्म पुरुषं प्रणवस्वरूपम् प्रत्यगानन्दं ब्रह्म पुरुषं प्रणवस्वरूपम् अकार उकार मकार इति तानेकधा समभरत्तदेतदोमिति यमुक्त्वा मुच्यते योगी जन्म संसार बन्धनात् ॐ नमो नारायणायेति मन्त्रोपासकः वैकुण्ठभुवनलोकं गमिष्यति तदिदं परं पुण्डरीकं विज्ञानघनम् तस्मात् तदिदावन्मात्रम् तस्मात् तदिदावन्मात्रम् दावन्मात्रम् तस्मात् तदिदावन्मात्रम् ब्रह्मण्यो देवकी पुत्रो ब्रह्मण्यो मधुसूदनो सर्वभूतस्थमेकं नारायणम् कारणरूपमकार परब्रह्मो एतदथर्वशिरो योधीते एतदथर्वशिरो योधीते प्रातरधीयानो रात्रिगतं पापं नाशयति पापं नाशयति प्रार्थयतीयानो रात्रिकृतं पापं नाशयति सायमधीयानो दिवसकृतं पापं नाशयति सायमधीयानो दिवसकृतं पापं नाशयति दिवसकृतं पापं नाशयति सायमदीयानो
दिवसकृतं पापं नाशयति माध्यन्दिनमादित्याभिमुखो धियानः आद्यन्दिनमादित्याभिमुखो दीयाना आद्यन्दिनमादित्याभिमुखो दीयाना यानः यानः पञ्चपातक उपपातकात् प्रमुच्यते पञ्चक पातक पञ्चपातक उपपातकात् उपपातकात् प्रमुच्यते उपपातकात् प्रमुच्यते पञ्चपातक उपपातकात् प्रमुच्यते सर्ववेदपारायण पुण्यं लभते लभते नारायण सायुज्यमवाप्नोति नारायण सायुज्यमवाप्नोति नारायण सायुज्यमवाप्नोति नारायण सायुज्यमवाप्नोति नारायण सायुज्यमवाप्नोति य एवं वेद एवं वेद इत्युपनिषत् उपनिषत् नमो ब्रह्मणे धारणं मे अस्त्वनिराकरण धारयिता भूयासं कर्णयो श्रुतं माच्योढ्वं ममामुष्यवो हरिः ॐ श्रीगुणार्पणमस्तु